ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಶನಿದೇವರು ಕರ್ಮ ಫಲಗಳನ್ನು ಕೊಡುವ ಜೊತೆ ಅಪಾರ ಸಂಪತ್ತನ್ನು ಕೂಡ ಕೊಡುತ್ತಾರೆ ದಶರಥ ಮಹಾರಾಜರು ಬರೆದ ಶನಿದೇವರ ಮಂತ್ರವೊಂದನ್ನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಕೇಳೋಣ ಈ ಮಂತ್ರದ ಹೆಸರು ದಶರಥ ಕೃತ ಶನೈಶ್ವರ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ಎಷ್ಟೇ ದೊಡ್ಡ ಶನಿದೋಷವಿದ್ದರೂ ಅದು ಪರಿಹಾರವಾಗುತ್ತದೆ ತೊಂದರೆಗಳು ಜೀವನದಿಂದ ಓಡುತ್ತವೆ ಮನಸ್ಸಿನ ಚಿಂತೆ ಹಾಗೂ ಕಿರಿಕಿರಿಗಳು ದೂರವಾಗುತ್ತವೆ ಮತ್ತು ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಇವತ್ತಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಜ್ಞಾನಿ ಹಾಗೂ ಅಜ್ಞಾನಿಗಳ ಬಗ್ಗೆ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ತಸ್ಯಾಂ ಯಸ್ಯಾಂ ಯೂತಾನೀ ಸಾ ಪಶ್ಯತೋ ಮುನೇಹೇ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಎಲ್ಲಾ ಪ್ರಾಣಿಗಳಿಗೆ ಯಾವುದು ರಾತ್ರಿಯೋ ಆ ರಾತ್ರಿಯಲ್ಲಿ ಸಂಯಮಿಯು ಅಂದರೆ ಸ್ಥಿತಪ್ರಜ್ಞನು ಜಾಗೃತನು ಆಗಿರುವನು ಎಲ್ಲ ಪ್ರಾಣಿಗಳು ಎಚ್ಚರಿರುವಾಗ ವಿಚಾರಿಯಾದ ಮುನಿಗೆ ರಾತ್ರಿಯಾಗಿರುವುದು ಅಜ್ಞಾನಿಗಳಿಗೆ ಜ್ಞಾನವು ರಾತ್ರಿ ಆದರೆ ಜ್ಞಾನಿಗಳಿಗೆ ಆ ಜ್ಞಾನವೇ ಹಗಲು ಅಜ್ಞಾನಿಗಳು ಪ್ರವೃತ್ತರಾದ ವಿಷಯಗಳಲ್ಲಿ ಜ್ಞಾನಿಗಳು ಕಣ್ಣು ಮುಚ್ಚುತ್ತಾರೆ ಜ್ಞಾನಿಗಳು ಪ್ರವೃತ್ತರಾದ ನಿಷ್ಕಾಮ ಕರ್ಮಗಳು ಅಂದರೆ ಹಗಲು ಅಜ್ಞರಿಗೆ ಬೇಡಾಗುತ್ತವೆ ಇವೆಯವರ ಹಗಲು ರಾತ್ರಿಗಳು ಎಂದು ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿದಂತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೇ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ದೇವಾಸುರ ಮನುಷ್ಯಾಶ್ಚ ಪಶು ಪಕ್ಷಿ ಸರಿ त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर पशुपक्षि सरीसपाः स्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर पशुपक्षि सरीसपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी सृपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशु वृजन्ति च देवासुरमनुष्याश्च पशुपक्षि स्रपाः त्वया विलोकिताः सौरे दैर्यमाशुवृजन्ति च देवासुर पशुपक्षि पशुपक्षिसरीस्रपाः त्वया विलोकिताः विलो सौरे दैर्यमाशु वृजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशुवृजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभृजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशु भ्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैर्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैर्यमाशु ग्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशु गृजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर पशुपक्षि सरीसपाः सृपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर पशुपक्षि सरीसपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु वृजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशु वृजन्ति च देवासुर पशुपक्षि सरीसपाः स्रपाः त्वया विलोकिताः सौरे दैर्यमाशुवृजन्ति च देवासुर पशुपक्षि सरीसपाः त्वया विलोकिताः विलो सौरे दैन्यमाशु व्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशुमृजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशुवृजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैर्यमाशुभृजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैर्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैर्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुर पशुपक्षि सरीसपाः स्रपाः त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुर पशुपक्षि सरीसपाः त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर पशुपक्षि सरीसपाः <थाँगाओ> स्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर पशुपक्षि सरीसपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर पशुपक्षि सरीसपाः सृपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर पशुपक्षि सरीसपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः दैन्य सौरे दैन्यमाशुव्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु ग्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुरमनुष्याश्च पशुपक्षि सरीसपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर पशुपक्षि पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर पशुपक्षि पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुरमनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु भ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी स्रपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशु व्रजन्ति च देवासुर पशुपक्षि सरीसपाः स्रपाः त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर पशुपक्षि सरीसपाः त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च त्वया विलोकिताः सौरे दैन्यमाशुव्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरी त्वया विलोकिताः सौरे दैन्यमाशुभ्रजन्ति च देवासुर मनुष्याश्च पशुपक्षिसरीस्रपाः त्वया विलोकिताः सौरे धैर्यमाशुव्रजन्ति च